ऋत्विक प्रार्थना। ब्रह्मणः सन् तुमेशस्ताः पापात् पान्तु समाहिताः। देवानां च वदातारः पातारः सर्वदेहिनां। जपयज्ञेश तथा होमेर्दानेश च विविधैः पुनः। देवानां च ऋषीणां च तृप्यर्थं याजकाः कृताः। यत् येषां देहे स्थिता वेदाः पावयन्ति जगत्त्रयं। रक्षन्तु सततं ते मां ग्रहयज्ञे व्यवस्थिताः। ब्रह्मणा जङ्गमं तीर्थं त्रिषु लोकेषु विश्रुतं। येषां वाक्योदकेनैव शुद्धयन्ति मलिना जनाः। पावनाः सर्ववर्णानां ब्रह्मणा ब्रह्मरूपिणः। सर्वकर्म रता नित्यं वेदशास्त्रार्थकोविदाः। श्रोत्रियाः सतयवासश्च ग्रहध्यानरताः सदा। यद्वाक्यामृतसंसिक्ता रिद्धिं यान्ति नरद्रुमाः। अङ्गीकुर्वन् तु कर्मेतत् कल्पद्रुमसमाश्रितः। यथोक्तनियमैर्युक्ता मन्त्रार्थे स्थिरबुद्धयः। यत्कृपालोचनात् सर्वा हृदयो वृद्धिमाप्नुयुः। गृहयज्ञे मया पूज्या सन्तु मे नियमान्विताः। अक्रोधनाः शोचपराः सततं ब्रह्मचारिणः। ग्रहध्यानरता नित्यं प्रसन्नः मनसः सदा। अदुष्टभाषणाः सन्तु मा सन्तोपरनिन्दिकाः। ममापि नियमाहेते भवन्तु भवतामपि। ऋत्विजश्च यथा पूर्वं शक्रादीनां मखे भवन्। यूयं तथा मे भवत ऋत्विजोद्विजसत्तमाः। ग्रहयागस्य यनिष्पत्तो भवन्तो अभ्यर्थिता मया। सुप्रसन्नैः प्रकर्तव्यं शान्तिकं विधिपूर्वकम्। इति ऋत्विक प्रार्थना, ऋत्विक ब्राह्मण प्रार्थना।